ॐ नमो भगवते वासुदेवाय। श्रीशुक उवाच यः पुरोरवसः पुत्र आयुस्तस्याभवन् सुताः नहुषः क्षत्रवृद्धश्च रजीरम्भश्च वीर्यवान् अनेना इति राजेन्द्र शृणु क्षत्रवृद्धोऽन्वयम् क्षत्रवृद्धसुतस्यासन् सुहोत्रस्यात्मजास्त्रयः काश्यः कुशो गृत्समद इति गृत्समदादभूत् शुनकः शौनको यस्य बह्वृच प्रवरो मुनिः काश्यस्य काशिस्तत्पुत्रो राष्ट्रो दीर्घतमः पिता धन्वन्तरिर्दैर्घतमायुर्वेदप्रवर्तकः यज्ञभुग्वासुदेवांशस्मृतमात्रार्तिनाशनः तत्पुत्रः केतुमानस्य जज्ञे भीमरथस्ततः दिवो दासोऽद्युमांस्तस्मात् प्रतर्दन इति स्मृतः स एव शत्रुजिद्वत्सरितध्वज इतीरितः तथा कुवलयाश्वेति प्रोक्तोऽलर्कादयस्ततः षष्टिवर्षसहस्राणि षष्टिवर्षशतानि च नालर्कादपरो राजन्मेदिनीं बुभुजे युवा अलर्कात् सन्ततिस्तस्मात् सुनीधोऽथ सुकेतनः धर्मकेतुः सुतस्तस्मात् सत्यकेतुरजायत धृष्टकेतुः सुतस्तस्मात् सुकुमारः क्षितेश्वरः वीतिहोत्रस्य भर्गोतो भार्गभूमिरभून्नृपः इति मे काशयो भूपाः क्षत्रवृद्धान्वयायिनः रम्भस्य रभसः पुत्रो गम्भीरश्चाक्रियस्ततः तस्य क्षेत्रे ब्रह्मजज्ञे शृणुवंशमनेन सह शुद्धस्ततः शुचिस्तस्मात् त्रिककुद्धर्मसारथिः ततः शान्तरयो जज्ञे कृतकृत्यः स आत्मवान् रजेः 500 पुत्राणाममितौजसा देवैरभ्यर्थितो दैत्यान् हत्वेन्द्रायाददाद्दिवम् इन्द्रस्तस्मै पुनर्दत्त्वा गृहीत्वा चरणौ रजेः आत्मानमर्पयामास प्रह्लादाद्यरिशङ्कितः पितर्युपरते पुत्रायाचमानाय नो ददुः त्रिविष्टपं महेन्द्राय यज्ञभागान् समाददुः गुरुणा हूयमानेऽग्नौ बलभित्तनयान् रजेः अवधीद्भ्रंशितान् मार्गान्न कश्चिदवशेषितः कुशात् प्रतिः क्षात्रवृद्धात् सञ्जयस्तत्सुतो जयः ततः कृतः कृतस्यापि जज्ञे हर्यवनो नृपः सह देवस्ततो हीनो जयसेनस्तु तत्सुतः संकृतिस्तस्य च जयः क्षत्रधर्मा महारथः क्षत्रवृद्धान्वया भूपा शृणुवंशं च नाहुषात् इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां नवमस्कन्धे चन्द्रवंशानुवर्णने 17. सर्वत्र गोविन्दनाम संकीर्तनं गोविन्द गोविन्द।